निमग्नास्तां समुद्धर। त्वमेवैका स्वयं व्यक्ता समर्थासि तथा भव। श्रीवाणी सर्वजगतां जननि प्रमोदे जिह्वाग्रवासिनी मनोहर वेधसस्त्वं वाञ्छाप्रदायिनी समाश्रित भक्तकोटेः श्रीपद्मजातदयिते तव सुप्रभातम्। तव सुप्रभातमखिलार्थदायिनी कमनीयगात्री करुणातरङ्गिणी कमलायताक्षी मदनेन्दुमण्डले परमेष्ठि देवी सुरसुन्दरी सुते श्रीव्यासपूजितपदाम्बुजकोमलाङ्गी कान्तस्वराञ्चितविशेषविभूषिताङ्गी कालेयमौक्तिकशशाङ्कसुशोभिताङ्गी श्रीवाणी वासरपुरे तव सुप्रभातम्। श्रीगौतमीतटसमीकृतसैकतेन व्यासेन सेचननमाहितशीकरैश्च श्रीषोडशीमनुजपेन निरूपिता त्वं श्रीवाणी वासरपुरे तव सुप्रभातम्। वल्लीत्रयान्तरसुचक्रसमर्चनेन श्रीमन्त्रवाक्भवसमुच्चयकूटदेशे व्यक्तासि रक्षितुमितः स्वयमेव देवी श्रीवाणी वासरपुरे तव सुप्रभातम्। श्रीमन्त्रराजतनुबीजविराजमाना ओङ्कारतत्त्वविशदाय गृहीतमूर्तिं त्वां पण्डिता भुवि भजन्ति सरस्वती श्रीवाणी वासरपुरे तव सुप्रभातम्। ओङ्कारपञ्जरसुतीं निगमान्तवेद्यां क्रीं मातृकावरण श्रीं युतभुञ्च सौरैं धीं सौश्च सैङ्गतदशाक्षरदेवि वन्दे श्रीवाणी वासरपुरे तव सुप्रभातम्। संसारतारकमहामनुबीजवर्णां मायामयीं गुणमयीं सगुणोद्भवां त्वां शक्तित्रयात्मकचितीति जपन्ति बुद्धाः श्रीवाणी वासरपुरे तव सुप्रभातम्। सौन्दर्यवारिधि तरङ्गपरापरायां वेलानिरूपकमनोहरदेहदीपे सर्वोपमाननिचयस्य समोपये श्रीवाणी वासरपुरे तव सुप्रभातम्। सङ्गीतवाङ्मयकलाप्यसुहासनेत्री रागैश्च षोडशसहस्रविधिश्च गीते आनन्ददायकरसैर्नविधिश्च पूर्णे श्रीवाणी वासरपुरे तव सुप्रभातम्। सौभाग्यदे त्वमिह विद्युमवर्णलक्ष्मीः विद्याप्रदे त्वमिह गौतसुधांशुवाणी शत्रुञ्जये त्वमिह नीलकमालकाली श्रीवाणी वासरपुरे तव सुप्रभातम्। श्रीचक्रमन्दिरविहारिणि राजलक्ष्मीः राधासुधाकर शिरोमणि नीलवेणी राजीवलोचन शिरीष सुमाग्रनासे श्रीवाणी वासरपुरे तव सुप्रभातम्। कौमारसेन शिखरे सुखवासयोग्ये सूर्येन्द्र विष्णु शिवपुत्र गणेश मुख्यैः वासिष्ठवारुणिवरैश्च सुपूततीर्थे श्रीवाणी वासरपुरे तव सुप्रभातम्। अष्टाब्जपुञ्जितविशेषवयोविलासे बिम्बाधराञ्चितसुहासविलासरेखे कारुण्यपूरितदृगञ्चलरम्यमूर्ते श्रीवाणी वासरपुरे तव सुप्रभातम्। औदुम्बराख्यतरुमूलपवित्रदेशे दत्तावधूतयतिरत्र गृहीतदीक्षः जप्त्या त्वदीयशुभनाम बभूव सिद्धः श्रीवाणी वासरपुरे तव सुप्रभातम्। प्रत्यूषरञ्जितनवाकमरीचिपुञ्जाः प्रान्तप्रशान्तप्रकृतिं रमणीयदृश्यां सम्भावयन्ति च विरच्य सरस्वतीह श्रीवाणी वासरपुरे तव सुप्रभातम्। नित्यं तवार्चकसुधीश्च मुखारविन्दं श्रीखण्डचूर्णहरितालसुगन्धतीर्थैः ब्राह्मे मुहूर्तसमये रचनां करोति श्रीवाणी वासरपुरे तव सुप्रभातम्। सप्तस्वराञ्चितमनोहरनादयुक्तैः प्राभातकालिकसुनादविनोदरागैः गायन्ति कोकिलमयूरमरालचक्राः श्रीवाणी वासरपुरे तव सुप्रभातम्। दीक्षाविधान। कटाक्षभिक्षं याचन्ति तानिति गृहस्थ तदात्मरूपान् श्रीवाणिवासरकुले तव सुप्रभातम्। योगीश मानस सरोवर राजहंसी भक्ताळि मानस सरोज विहार भृङ्गी श्रीचक्र षोडश महामनु बीजवासे श्रीवाणिवासरपुरे तव सुप्रभातम्। ज्ञानात्मिके विविध वस्तु विवेकरूपे इच्छात्मिके भगवदात्म समानरूपे यत्नात्मिके परमधाम समाप्तरूपे श्रीवाणिवासरपुरे तव सुप्रभातम्। सिञ्जानकङ्कण निनाद विनोदपाणे वीणा विवादन विचुम्बित पूर्णरागे विन्यस्तहस्तभ्रुकुटीचुबुकाक्षि वत्से श्रीवाणिवासरपुरे तव सुप्रभातम्। कूजन्ति देवि चरणायुध पक्षि सङ्गाः गायन्ति देवि तव मागध वन्दि वृन्दाः अर्चन्ति देवि भुवि वैदिक काव्यस्य शाः श्रीवाणिवासरपुरे तव सुप्रभातम्। दिव्यापगा विकसिताच्छ सुवर्ण पुष्प हस्ताश्च मन्त्र पठनानुरणेन देवाः तिष्ठन्ति देवि तव मन्दिर मुख्य मार्गे श्रीवाणिवासरपुरे तव सुप्रभातम्। दिक्पालकाश्च तव पीठककोणदेशे श्रीचक्रमन्दिर नवावरणेषु देवाः स्थित्वा च मङ्गलपुरश्चरणं पठन्ति श्रीवाणिवासरपुरे तव सुप्रभातम्। इत्थं सरस्वति कृतं चिन वेङ्कणेन वेदान्तमन्त्र जप पाठ विधान पूर्वम् पारायणेन च पवित्र चरित्रगानं पुण्यावहं सकलमङ्गल सुप्रभातम्। इति श्रीवासर सरस्वती सुप्रभातं समाप्तम्।